शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्यतरश्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरको भुविरसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेति तन्मयतयोतरवोऽभिनेदो तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघमध्यात्मं मदितिदेशतां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लघयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म पासदां पुरदो मम भूतैर्महर्बर्य इमा पुरो विभो निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मका सोऽलङ्कृशिष्ट भगवान् वचांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अथ त्रयोदशोऽध्यायः श्रीशुक उवाच वृदे कदे त्रयो लोका विनाशक्रेण भूरिदः कसपाला ह्यभवन् सद्यो विज्वरा निर्वृतेन्द्रियाः देवर्षि पितृभूतानि दैत्या देवानुगा स्वयं प्रतिजग्मुस्वधिष्ण्यानि ब्रह्मेशेन्द्रादयस्ततः राजोवाच इन्द्रस्य निर्वृतेर्हेतुं श्रोतुमिच्छामि भो मुने येनासन् सुखिनो देवा हरेर्दुःखं कुतो भवत् श्रीशुक उवाच वृत्रविक्रमसंविघ्नाः सर्वे देवा सहर्षिभिः तद्वधायार्थयन्निद्रं नैचद्भीतो बृहद्वदात् इन्द्र उवाच स्त्रीभूर्जलद्रुमैरेणो विश्वरूपवदोद्भवं विभक्तमनुगृह्णद्भिर्वृत्रहत्याङ्क्वमार्ज्यमहं श्रीशुक उवाच ऋषयस्तदुपाकर्ण्य महेन्द्रम् इदमब्रुवन् याजयिष्याम भद्रं ते हयमेधेनमास्मभैः हयमेधेन पुरुषं परमात्मानमीश्वरम् इष्टनारायणं देवं मोक्षस्येऽपि जगद्वदात् ब्रह्मः पृतता गोघ्नो मातृकाचार्यः कवान् स्वादपुलः कसवो वापि शुद्ध्येरन्यस्य कीर्तनात् तमश्वमेधेन महामखेन श्रद्धान्वित्वास्माभिरनुष्ठेन छत्वापि सभ्रमच्चराचरं त्वं न लिप्यसे किं खलनिग्रहेण श्रीशुक उवाच एवं संचोदितो विप्रैर्मरुत्वा नहनद्विपुं ब्रह्महत्याहते तस्मिन् आससादवृषा कपिम् तयेन्द्रस्मा सहत्तापं निर्वृतिर्नामुमयमाविशत् ह्रीमन्दं वाच्यतां प्राप्तं सुखयन्त्यपि नो गुणाः तां तदर्शानुधावन्तीं चाण्डाळीमिव रूपिणीं जरया वेपमानागीं यक्ष्मग्रस्तामसृट्पणां विगीर्य फलितां केशां तिष्ठत्तिष्ठेदि भाषिणीं मीनगन्ध्यः सुगन्धेन कुर्वतीं मार्गदूषणं न भोगदो दिशः सर्वाः सहस्राक्षो विशाम्बदे प्रागुदीचीं दिशं तूर्णं प्रविष्टो नृपमानसं स आवत्सत्पुष्करनाळतन्दून् अलब्धभोगो यदिहाग्निदूतः वर्षाणि सहस्रमलक्षितोऽन्तः सच्चिन्तयन् ब्रह्मवद्वाद्विमोक्षं तावत् त्रिणाकं न कुशशास विद्यातपो योगबलानुभावः स संबद्धैश्वर्यमदान्धबुद्धिर्नीतस्थिरश्चां गतिमिन्द्रपत्न्या तदो गदो ब्रह्मगिरोपहूत हृदम्बरध्याननिवारिकागः पापस्तु दिग्देवतया हदौजा
തം നാഭ്യഭൂതവിദം വിഷ്ണുപത്ന്യാ തം ച ബ്രഹ്മക്ഷയോഭ്യേത്യ ഹയമേധേന ഭാരത യഥാവദീക്ഷയാ ചക്രുഹു പുരുഷാരാധനേന അതേജമാനേ പുരുഷേ സർവദേവമയാത്മനി അശ്വമേധേ മഹേന്ദ്രേണ വിതതേ ബ്രഹ്മവാദിഭിः स वै त्वष्टाष्ट्रवदो भूयान् अपि पापचयो नृप नीदस्तेनैव शून्याय नीकार इव भानुना सववाजिमेदनयदोदितेन विधायमानेन मरीचिमिश्रैः इष्टादियज्ञं पुरुषं पुराण इन्द्रो महानास विदूदपापः इदं महाज्ञानमशेषपात्मनां प्रक्षालनं तीर्थपदानुकीर्तनं भक्त्युच्छ्रयं भक्तजनानुवर्णनं महेन्द्रमोक्षं विजयं मरुत्वदः तडेयुराख्यानमिदं सदा बुधाः शृण्वन्त्यदो पर्वणि पर्वणीन्द्रियं धन्यं यशस्यं निखिलाकमोचनं निरिपुञ्जयं स्वस्त्ययनं तदायुषम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे इन्द्रविजयो नाम त्रयोदशोऽध्यायः। श्रीहरे नमः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।